श्रीचन्द्रस्तोत्रम्। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानातो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा ससोमः प्रीयतां मम। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानातो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा ससोमः प्रीयतां मम। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानातो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। ओषधीनां च यो राजा ससोमः प्रीयतां मम। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानातो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च
ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा ससोमः प्रीयतां मम। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानातो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा ससोमः प्रीयतां मम। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानातो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः ओषधीनां च यो राजा ससोमः प्रीयतां मम। नमश्चन्द्राय सोमायेन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानातो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः ओषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्रकृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः
ओषधीनां च यो राजा शशोमः प्रीयतां मम।